अस्तु मान्यः मङ्गलाचरणं कुर्मः। ओ विश्वामिदेव सवितुर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मन्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य अस्माकं क्रमे त्रिपञ्चाशः पाठः गतपाठः प्रवृत्तः। अत्र वयम् अमनुष्यकर्तृके च इति एतस्य सूत्रस्य प्रत्युदाहरणात् आरम्भं कृतवन्तः। तत्र विगतपाठे अमनुष्यकर्तृके तत्र नाम टक् प्रत्ययः भवति। सुबन्ते कर्मण्युपपदे परन्तु कर्ता मनुष्यभिन्नः भवेत् तदा हन् धातोः टक् प्रत्ययः भवति इति पठितमासीत्। अत्र च प्रत्युदाहरणं दृष्टं यत् अमनुष्ये इति किम्। तथा चेत् आकुघातः इत्यत्र टक् न भवति। आकुघातः शूद्रः अत्र कश्चन मनुष्यः वर्तते अतः कारणात् टक् न भवति। अतः तत्र अन्यथा आकुघ्नः इति अनिष्टः प्रयोगः स्यात्। एवं तर्हि कथं बलभद्रः प्रलम्बघ्नः भवति, शत्रुघ्नः भवति, कृतघ्नः भवति इति चेत् तत्र अन्येन प्रकारेण व्युत्पत्तिः सूचिता। यथा मूलविभुजादित्वात् सिद्धम् इत्युक्तम्। ततः चोरघातः नगरघातः हस्ति इति तु बाहुल्काद् अणि च सिद्ध्यति। यदि मनुष्यकर्ता अत्र हस्ति नास्ति तर्हि अपि। ततः आम्, इदानीं तदनन्तरं शक्तौ हस्तिकपाटयोः इति सूत्रं पठितम्। शक्तिप्रसङ्गे गम्यमाने अथवा शक्त्यर्थे गम्यमाने हस्तिन् इति कर्मण्युपपदे अपि च कपाट इति कर्मण्युपपदे अपि हन् धातोः टक् प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। हस्तिघ्नः न कवाटघ्नश्चोरः। मनुष्यकर्तृकार्थमिदम् अस्ति इति च उक्तम्। इमानि एते द्वे उदाहरणे साधिते। कपाट इति अन्यः अपि अत्र पाठः दृश्यते। मन्यः एतावान् विषयः गते पाठे पठितः। मन्ये एषः विषयः भवतां स्पष्टः स्यात्। इदानीं वयं तर्हि एषः अस्माकं क्रमे त्रिपञ्चाशः पाठः प्रवृत्तः आसीत्, एवं खलु? आं महोदय। आ, आ, चतुष्पञ्चाशत्। अधुना तावत् अस्माकं क्रमे चतुष्पञ्चाशत्। चतुष्पञ्चाशः पाठः अथ चतुष्पञ्चाशत्तमः पाठः आरब्धः भवति। तत्र अग्रे सूत्रमस्ति। पाणिघट्टाडघौ शिल्पिनि इति। अत्र
पाणिघः ताडघौ प्रथमाविभक्तेः द्विवचनान्तं भवति। शिल्पिनि सप्तमी विभक्तेः एकवचनान्तं भवति। शिल्पिन् इति शब्दस्य पाणिघश्च ताडघश्च पाणिघः ताडघौ इतरेतरयोगद्वन्द्वः। शिल्पम् शिल्पम् अर्थात् कला। शिल्पम् अस्य अस्ति इति शिल्पी शिल्पशब्दात् तदस्यास्त्यस्मिन् इति मतुपिति मतुबर्थे मतुप् प्रत्ययः भवति तदा शिल्पी इति शब्दः सिद्धः भवति। एवञ्च आम् प्रकृते आ, आम् तदेव सूत्रस्य अर्थः कः तत् ग्रन्थकारेण मूले उक्तमस्ति नाम हन् धातोः अत्र अनुवृत्तिः भवति धातोः प्रत्ययः परश्च इत्यादिकं सर्वम् आगच्छत्येव टक् प्रत्ययः अपि अनुवर्तते ततः पश्यन्तु सूत्रार्थं हन्तेः नाम हन् धातोः टक् टक् इति प्रत्ययः भवति टिलोपः नाम अत्र निपातनविशेषः एषः अस्ति टिलोपः नाम हन् धातोः यः अन् इति टिलोपः अस्ति अन् इति यः टिः अस्ति तस्य लोपः भवति घत्वञ्च अपि च हन् धातोः हकारस्य स्थाने घकारोऽपि भवति एतावन्तः विषयाः एतत् शब्दद्वये अत्र निपात्यन्ते कदा यदा पाणि ताड एतत् द्वयम् उपपदभूतम् अत्र भवति उपपदत्वेन प्रयुज्यते तदा अर्थात् पाणि इति उपपदे ताड इति उपपदे च हन् धातोः टक् प्रत्ययः निपात्यते किञ्च टिलोपः हकारस्य घकारः एतावन्ति कार्याणि अत्र निपातनेन साक्षात् स्वीक्रियन्ते निपातनं च सिद्धप्रक्रियस्य निर्देशः निपातनं भवति इति अस्माभिः पूर्वं नाम सन्धिप्रकरणादारभ्य श्रूयमाणम् अस्ति एव आम् तर्हि तत्र पाणिघः ताडघः अपि च शिल्पी अयमपि अर्थः अत्र अपेक्षितः पाणिना हन्ति इति पाणिघः पाणिः नाम करः तत्र मृदङ्गवादनादिषु पाण्योः प्रयोगः भवति खलु पाणिभ्यां मृदङ्गवादकः हन्ति नाम तत्र गतिं करोति हन् धातोः अर्थद्वयं खलु हननं गतिः च हन हिंसा गत्योः अतः पाणि उपपदे हन् धातोः टक् प्रत्ययः तस्य अवशिष्यते हन् इत्यत्र अन् इति टेः लोपः हकारस्य घकारः एतत् सर्वमपि निपातनेनैव सिद्ध्यति अतः पाणि घ न तत्र मृदङ्गवादनं तबलावादनम् इत्यादयः ये भवन्ति खलु वादनं कुर्वन्ति ते पाणिघाः अथवा पाणिघाः इति उच्यते तेषां कृते अन्यः अपि शब्दः अस्ति ताडघः तर्हि ताड इति उपपदे सति ताडं हन्ति इति विग्रहः कर्तुं शक्यते ताड् इति उपपदे सति हन् धातोः एवं टक् प्रत्ययान्तः ताडघ शब्दः सिद्धः भवति तदेव ताडनविशेषं कृत्वा दण्डेन वा हस्तेन वा वाद्ययन्त्रविशेषं मृदङ्गादिकं वादयति यः सः ताडघः भवति यतः तत्र शिल्पी सा एका कला भवति तदपि शास्त्रं भवति कला भवति कलायां गम्यमानायामेव एतत् शब्दद्वयस्य निपातनं भवति मान्यः प्रायः पर्यायशब्दौ एतौ इति भाति तथापि एकवारं ताडघ शब्दस्य अन्यविधः अर्थः अस्ति वा एकवारं कोशं पश्यामि महोदय तत्र विग्रहवाक्यं किं भवति पाणिकः पाणिना हन्ति वा
हा तत्र तृतीया विभक्ति भवति हा वा? पाणिना हन्ति अथवा पाणिभ्यां हन्ति। पाणिभ्यां हन्ति इति भवति किल, अस्तु। हम्म, ताडकः इत्यस्य किं भवति? ताडघः एतस्य तदेव। हम्म, ताडेन ताडेन हन्ति। ताडं नाम तृतीया भवति वा? हा, हा, अस्तु। प्रायः तद् वरं ताडेन हन्ति नाम तत् ताडनविशेषं कृत्वा तत्र हननं करोति इति। नाम ताडनक्रियाविशेषं कृत्वा ताडनं अस्तु अस्तु। ताडः एव ताडनं ताडनक्रियाविशेषं कृत्वा तत्र तस्य उपरि संस्थाप्य हननं करोति नाम गतिं करोति वाद्ययन्त्रं वादयति इति भावः। तथा अत्र अवगन्तव्यं मन्ये। स्पष्टं वा? आं महोदय, स्पष्टमस्ति। हम्म। ततः अग्रे पश्यामः। तत्र प्रत्युदाहरणं प्रस्तूयते। प्रत्युदाहरणमस्ति शिल्पिनि किं पाणिघातः इति। एवं खलु ताडघातः इति। अत्र शिल्पार्थः नास्ति। एतत् स्मर्तव्यम्। शिल्पार्थे गम्यमाने एव तत्र आम् एतयोः शब्दयोः निपातनम् अस्माभिः अवगन्तव्यम्। नान्यथा इति अस्ति। यदि इदं पाणिनिना ताडनं तु एवमपि भवति खलु कथञ्चित् नाम माता पुत्र उत्तरं ताडयति अथवा ताडयति, गद्यं ताडयति पाणिघातः इति वदन्ति वा? तावदेव अथवा अस्तु, मल्लः मल्लं ताडयति किमपि सत्यम्। अतः तत्र टक् न भविष्यति तत्र तदेव कर्मण्यण् इत्यनेन अणि पाणिघः ताडगः इति रूपद्वयं सिद्धं भवति। तर्हि तत्र वाद्यविशेषः अस्ति, तस्मिन्नेव तत्र अ, टक् प्रत्ययः भवति इति भवती वदति वा? तत्र आम् आम् नाम पाणिकः वाद्यविशेषः अस्ति, हा तदेव ताडकः अपि किमपि कलाविशेषः सः। कलाविशेषः, सत्यं सत्यम्, अस्तु। हा, सा काचित् कला इति अस्ति मन्ये। सम्यक्। आम् आम्, अस्तु महोदय, अग्रे। अग्रे राजघ उपसङ्ख्यानम् वार्तिककारः कथयति यद् अत्र तु एकः अन्यः अपि शब्दः राजघ इत्याख्यः तत्र योजनीयः अस्य शब्दस्यापि निपातनेन तत्र सिद्धिः वक्तव्या शिल्प्यर्थे एव प्रायः आम् शिल्प्यर्थः एव तर्हि प्रकृते राजं हन्ति इति भवति न, राजगः। राजानं राजानं राजानं, क्षम्यतां, राजानं द्वितीया भवति, आम् अस्तु। द्वितीय राजानं हन्ति। नो चेत् राज्ञा हन्ति वा इति भवति वा? हा न न अत्र दत्तमेव अस्ति ओ, राजानं राजानं हन्ति हन्ति, अस्तु अस्तु। राजघः तर्हि राजन् इति उपपदे तत्र हन् धातोः एते प्रत्ययाः भवन्ति हम्म, एवमस्ति विशेषः राजघः इति राजन् हन् न लोपः प्रातिपदिकान्तस्य इत्यनेन न एषापि वार्तिके निपातनवशात् सिद्ध्यति नाम सूत्रे राजकशब्दस्यापि अन्तर्भावः करणीयः तर्हि समीचीनं भवति किल? हा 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 तर्हि
तर्हि तदेव अत्रापि शिल्पमेव कला एव राज्ञः हननं किं तथा सरलमस्ति वा अतः सः तथा प्रशिक्षणं प्राप्तवान् तथा अत्यन्तं प्रशिक्षितः सैनिकः अस्ति यः साक्षात् राज्ञः हननमेव करोति अतः राजघशब्दः अपि अत्र पठनीयः इति वार्तिककारः कथयति एतावानेव विषयः अत्र स्पष्टम् आम् आम् ततः तत्र व्याख्याने किमपि लिखितम् एकवारं पश्यति वा हस्ति हस्तिघ्नः तत्र किमस्ति हस्तिनं पाणिनिताडनं हन्तुं शक्तः इत्यर्थः हस्ति कुत्र अस्ति ओ तत् पूर्वसूत्रे तत्तु अस्ति प्राक्तनसूत्रस्य विषयः प्राक्तन ओके ओके पाणिना हन्ति इति पाणिकः ताडः ताडनं तेन हन्ति इति ताडकः हम्म ताडः ताडनं ताडः वा एव ताडनं तद् उक्तमासीत् खलु ताडः एव ताडनं नाम ओ ताडनविशेषक्रियया हम्म हन्ति मृदङ्गादिषु ताडयति इति भावः अस्तु मल्लादिः इति उक्तम् आम् अस्तु आम् आम् राजगः उपसङ्ख्यानमिति राजगः शब्दे उक्तनिपातनस्य उपसङ्ख्यानम् इति अर्थः उक्तनिपातनस्य नाम उपसङ्ख्यानमिति हा सूत्रे यः निपातनविषयः उक्तः अस्ति सत्यं तस्य निपातनविषयस्य उपसङ्ख्यानं नाम वचनं करणीयम् इतोपि अत्र एकः शब्दः सूत्रे योजनीयः इति भावः अस्तु अस्तु महोदय अवगतम् तथा तर्हि अग्रे गच्छामः ए- एकम् अन्यं सूत्रं पठामः आम् अवश्यम् आढ्यसुबहग स्थूलपलितनग्नान्धप्रियेषु च्यर्थेष्वच्वौक्रियः करणे ख्युन् कथं पठति भवान् अस्तु अतः एवमस्ति सूत्रम् एतत् सामान्यतया नाम मन्दं पठितवान् अन्यथा यदा प्रवाहे कुर्मः पठामः तदा आढ्यसुबहस्थूलपलितनग्नान्धप्रियेषु च्यर्थेषु च्वौक्रियः करणे ख्युन् नाम तद् यदा वयम् अभ्यासं कुर्मः अथवा अस्माभिरपि पूर्वं अ, गुरुकुलसमये वा छात्रदशायाम् यदा अष्टाध्यायी अभ्यासः कृतः तदा सः संस्कारः तिष्ठति कश्चन अतः भवन्तः अपि यदि कुर्वन्ति अग्रे अग्रे निश्चयेन भवति अभ्यासः भवति अस्तु तावता टक् प्रत्ययः समाप्तः वा अधुना आं टकः तत्र इदानीं समाप्तिः जाता अग्रे भिन्नः प्रत्ययः आरभ्यते ख्युन् इति भवति प्रायः इति उक्तं ख्युन् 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 आम् ख्युन् अस्तु अस्तु अत्र सूत्रे पदच्छेदं पश्यामः आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु सप्तमी विभक्तेः बहुवचनान्तं भवति ततः स्व्यर्थेषु स्व्यर्थेषु सप्तमी बहुवचनान्तम् अच्वौ एतत् सप्तमी एकवचनान्तं क्रियः पञ्चमी विभक्तेः एकवचनान्तं करणे तृतीयान्तं सप्तमी विभक्तेः एकवचनान्तं करणे ख्युन् प्रथमान्तम् एवं पदपरिचयः इदानीं समासविग्रहं पश्यामः प्रथमस्य पदस्य आढ्यश्च सुभगश्च स्थूलश्च पलितश्च नग्नश्च अन्धश्च प्रियश्च आढ्य सुभग स्थूल पलित नग्नान्ध प्रियाः तेषु आढ्य सुभग स्थूल फलित नग्नान्ध प्रियेषु इतरेतरयोगद्वन्द्वः च्वि कश्चन प्रत्ययः स्वेः अर्थः च्वेः अर्थः इव अर्थः येषाम् ते च्यर्थाः बहुव्रीहि समासः भवति च्वेः अर्थः इव येषाम् च्वेः अर्थः इव अर्थः येषाम् ते च्यर्थाः तेषु च्यर्थेषु बहुव्रीहि इत्युक्तम् अग्रे
अच्चौ इति अस्ति खलु। अविद्यमानः च्विः यस्मिन् अथवा यस्य सः अच्युः तस्मिन् अच्युौ। हम्म? अन्येषु पदेषु समासः नास्ति क्रियः करणे ख्युन् इत्यादिकम्। कर्मण्यण् इत्यतः कर्मणि इति अनुवर्तते। सुपि स्थः इत्यतः सुपि। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। सूत्रार्थं पश्यामः। च्वेत् इति किम् अस्ति महोदय? च्वेत्थे इति किम् उक्तम्? तदेव तदग्रे वक्ष्ये। अस्तु च्विः अस्तु। कश्चन प्रत्ययः, तस्य च कश्चन अर्थो भवति। एषु नाम एषु उपपदेषु सत्सु तत्र आ, एषु च्यर्थेषु अच्यन्तेषु नाम तत्र आदौ तु इतः आयान्तु पश्यन्तु। एषु उपपदेषु तानि कानि आढ्य सुभग स्थूल फलित नग्न अंध प्रिय सप्त उपपदानि सन्ति एषु उपपदेषु। कीदृशेषु उपपदेषु? कर्मसु उपपदेषु नाम एतानि आढ्यादीनि सर्वाणि अपि कर्मपदानि अपेक्षितानि उपपदरूपेण। सम्यक्। पुनश्च कीदृशेषु उपपदेषु? च्यर्थेषु। हम्म? नाम येषु उपपदेषु च्यर्थः अपेक्षितः। च्यर्थः कः वक्ष्यते। केन च च्वि प्रत्ययः भवति, कस्मिन् अर्थे भवति वक्ष्यते। च्यर्थेषु। पुनः कीदृशेषु उपपदेषु? अच्यन्तेषु। अच्वौ इत्यनेन आगतः एषः अर्थः। अच्यन्तेषु नाम च्यर्थः तु तत्र भवेत्, परन्तु चि प्रत्ययः न भवेत् इत्यस्ति अपेक्षा। तर्हि एतादृशानि किं न भवेत् महोदय? तत् न अवगतम्। च्वेर्देषु तस्मात्। च्यर्थः भवेत्, परन्तु च्विः इति प्रत्ययः न भवेत्। ओ, च्विः इति प्रत्ययः न भवेत्। न भवेत्, तस्य अर्थः भवेत्। तस्य अर्थः तु भवेत्। तत् कथं बुध्यते? तदग्रे च्वेर्। ज्ञास्यति, अग्रे ज्ञास्यति। ओ, अस्तु। यथा तदर्थमादौ च्यर्थः ज्ञातव्यः, पुनः सः च्यर्थः तत्र अपेक्षितः, परन्तु च्विप् प्रत्ययः नापेक्षितः इति सर्वं ज्ञास्यते। तर्हि एतानि उपपदानि च्यर्थेषु प्रयुज्यमानानि स्युः, परन्तु च्विप् प्रत्ययः तत्र नापेक्षितः इत्यपि अस्ति। एतादृशेषु उपपदेषु सत्सु क्रियः नाम क्रिय लुक्रियकरणे इति यः धातुः, तस्मात् ख्युन् इति प्रत्ययः भवति इति एतस्य सूत्रस्य अर्थः भवति। एतत् सामान्यतया अस्माभिः ज्ञातं श्रुतं। पूर्णतया तु एषः अर्थः तदा स्पष्टः भविष्यति यदा वयम् एकस्य उदाहरणस्य सिद्धिं कुर्मः। सिद्धिकरणादपि पूर्वं च तत्र यदा एतत् च्यर्थम् अवगच्छामः तर्हि आगच्छन्तु इदानीं चिप् प्रत्ययं प्रति गच्छामः, किञ्चित् तत् स्मरामः। तत्र अभूत तद्भावे कृभ्वस्तियोगे कृभ्वस्ति सम्पद्य कर्तरि च्विः। अहं सूत्रमेव दर्शयामि। कृभ्वस्ति योगे कृभ्व सूत्रमेव पश्यन्तु। अभूत तद्भावे कृभ्वस्ति योगे सम्पद्य कर्तरि च्विः। दृश्यते?
आं महोदय दृश्यते। च्वी आ, प्रत्ययस्य विधायकं सूत्रम् अस्ति किल? आम् आम् कृ कृ भ्रू अस् इति एतेषामेव च्वी प्रत्ययः भवति। आमाम् आम् स्पष्टीकरोति, शुक्लीकरोति आम् इति। अस्तु अस्तु। स्पष्टं खलु? क्षिप्रत्यय तर्हि नाम अभूत तद्भावः कोऽर्थः नाम यः अभूतः यः यथा नास्ति तथा भावः तस्य आगच्छति। यथा अशुक्लं शुक्लं करोति शुक्लीकरोति। शुक्लः सः नास्ति, अशुक्लः अस्ति। अशुक्लं शुक्लं करोति शुक्लीकरोति। एतादृशाः विग्रहाः तत्र अभूततद्भावे उच्यन्ते। अत्र द्रष्टुं शक्नुवन्ति भवन्तः। अशुक्लः शुक्लः सम्पद्यते, तं करोति शुक्लीकरोति। हम्म? एवमेव अकृष्णः कृष्णः सम्पद्यते, तं करोति कृष्णीकरोति। एतादृशाः प्रयोगाः भवन्ति। काचित् कल्पना आगता तर्हि च्विप्रत्ययस्य च्व्यर्थस्य च? आं महोदय। आ, अभूत तद्भावे। आ, अभूततद्भावार्थे च्विप्रत्ययः भवति तस्य। हा, तत्र सम्पद्यकर्तरि इति उक्तं। तत् किमस्ति सम्पद्यकर्तरि? नाम सम्पद्धातोः तत्र कर्ता अपेक्षितः भवति। ओ एवम् अस्तु। भिन्नः अस्ति, दलं भिन्नं दलम्। सम्पद्यतेः कर्ता, अस्तु। सम्पद्यकर्ता। अतएव विग्रहेण पश्यन्तु। अशुक्लः शुक्लः सम्पद्यते, तर्हि सम्पन्न क्रिया या वर्तते तस्याः क्रियायाः एषः शुक्लः कर्ता अस्ति। सत्यम्। ओ। अतः सम्पद्यकर्तरि सम्पद्धातोः सम्पद एकः धातुः एव अस्ति। सम्पद्धातोः कर्ता सः भवेत् यस्मात् च्वि प्रत्ययः करणीयः अस्ति इति भावः। अस्तु महोदय। एवं खलु? हा। च्वि प्रत्ययस्य सर्वलोपः भवति। पुनः यथा अत्र पश्यन्तु शुक्ल कृ, शुक्ल च्वि कृ, च्वि एतस्य सर्वलोपः भवति। पुनः अस्य चौ इति सूत्रमस्ति, तेन लकारोत्तरवर्तिनः अकारस्य दीर्घः भवति। शुक्लीकरोति कृष्णीकरोति इत्यादीनि रूपाणि सिद्धानि भवन्ति। अतः प्रकृते यत् सूत्रम् अस्माभिः पठ्यमानं वर्तते तस्य अवगमनाय तत्र चिप्रत्ययः कौमुद्यामितः पूर्वं यः पठितः भवति तस्य स्मरणं किञ्चित् अपेक्षितं भवति। तच्च अस्माभिः अत्र कृतमेव। एवं खलु? महोदय सत्यम्। एवं ततः हम्म, अग्रे गच्छामः। पश्यन्तु। हा, तर्हि अत्र किमुक्तं? च्यर्थः अपेक्षितः, चि प्रत्ययस्तु नापेक्षितः। सूत्रार्थे पश्यन्तु। च्यर्थेषु अच्यन्तेषु चि प्रत्ययस्तु नापेक्षितः। तद् विवक्षया भवति। पश्यन्तु उदाहरणमेकं यद् पठिष्यन्ति तदा ज्ञास्यन्ति। अनाढ्यम् आढ्यं कुर्वन्ति अनेन। पश्यन्तु अशुक्लं शुक्लं सम्पद्यते तं करोति शुक्लीकरोति। तद्वद् विग्रहः अस्ति खलु अभूत तद्भाव अभूत तद्भावे। भूत तद्भावः कः? च्यर्थः अस्ति। तादृशः विग्रहः कृतः खलु। अनाढ्यमाढ्यं कुर्वन्ति अनेन। अपि च करणे अपेक्षितम् अत्र ख्युन् प्रत्ययः करणे अपेक्षितः, अतः एव अनेन इति श्रूयते। अनाढ्यम् आढ्यं कुर्वन्ति अनेन इति आढ्यं करणम्। तर्हि अभूततद्भावः अस्ति अत्र। अभूततद्भावप्रकटनाय एवं रीत्या तत्र विग्रहः उच्यते, लौकिकविग्रहः उच्यते। अलौकिकविग्रहः तु अस्य आढ्य अम् कृ इत्येव भविष्यति। तर्हि अर्थः नाम च्यर्थः एव केवलम् अत्र विवक्ष्यते, चित् प्रत्ययस्तु न भवति। चित् प्रत्ययः यदि स्यात् तर्हि अनिष्टं रूपं स्यात् तद् अग्रे वक्ष्यते। अतः आढ्य अम् कृ ख्युन्, ख्युनः यु अवशिष्यते, अनादेशः सुबधातुप्रातिपदिकयुक्तेन अमः लुक्। आढ्य
कृ अन सार्वधातुकारधातु इत्यनेन धातोः गुणः आढ्य कर अन आढ्यकारन पुनः सूत्रं पूर्वं पठितं खलु अस्माभिः अरुर्द्विषदजन्तस्य मम् इत्यनेन ममागमः भवति मम म अवशिष्यते आढ्य म कारण मकारस्य अनुस्वारः भवति मोनुस्वारः आढ्यं कारण णत्वम् आढ्यं कारण सुविभक्तिकार्यं च कृत्वा आढ्यं कारण आढ्यं कारणम् इति रूपं सिद्धं भवति सम्यक् मन्ये आम् शृण्वन्ती अस्मि। तथा अवगतं खलु उदाहरणम् उदाहरणम् अवगतं, परन्तु पुनः श्रोतव्यमस्ति किञ्चित् ईषत् मध्ये। आ, तत्र आढ्यं करणम् इति किम् अस्ति आढी, तत्र मूलवाक्ये तु कुर्वन्ति अनेन इति उक्तम्, आढ्यकरणम् इति उक्तम्। अतः करणम् इति कथं सिद्धम् इति भवता उक्तं तदेव किल। आम् आढ्यम् उपपदम् आढ्यं समग्रस्य सूत्रार्थस्य अहम् अत्र एप्लिकेशन् कृतवान् अस्मिन् आम् आम् उदाहरणे आम् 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 सत्यम्। अस्तु, एकवारं शृणोमि पुनः तत्र। आ, भवती एकवारं श्रुतवती खलु न शृणोमि, तस्मात् अनन्तरं कक्षायाः अनन्तरम् एकवारं पुनः शृणोमि। ओ व्यस्तता जाता आसीत् वा अस्तु हा, चिन्ता मास्तु महोदय तत्र। तर्हि अद्य एतावत् भवतु प्रत्युदाहरणात् अग्रे पठिष्यामः महोदय शक्यते शक्यते महोदय। अस्तु एकवारं पुनः श्रोतव्यं तत् द्वितीय उदाहरणम् एकवारं। च्वी प्रत्ययस्य अवगतं, तस्मात् अनन्तरं च्वी अर्धे नास्ति इति वदन् अस्ति भवता, अतः तत्र एकवारं तत् स्पष्टं नास्ति, एकवारं शृणोमि। अस्तु मान्य तर्हि हा, अद्यतनं पाठम् उपसंहरे मङ्गलम् अस्तु महोदय। ॐ श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिरहर्तिवम् तोष्टुयमानोऽप्यगुणो विभ्रुविजयते तरान् नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यः नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः एवञ्च पूर्वकृदन्त वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्यास्य एषः चतुष्पञ्चाशः पाठः अस्माकं क्रमे सम्पन्नतां गतः अग्रिमे पाठे अग्रिमं विषयम् आदाय पुनः उपस्थिताः भविष्यामः तावता नमो नमः मन्ये शुभदिनम्